दशकं 37 श्रीकृष्णावतार प्रस्तावः। सान्द्रानन्दतनो हरे ननु पुरा दैवासुरे सङ्गरे त्वत्कृता अपि कर्मशेषवशतो ये तेन याता गतिं तेषां भूतलजन्मनां दितिभुवां भारेण दूरादिता भूमि प्राप विरिञ्चमाश्रितपदं देवै पुरैवागतैः। हा हा दुर्जन भूरिभारमतितां पाथो निदौ पातुकाम् एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुर प्रलाप विवशाम् आलोक्य दाता महीं देवानां वदनानि वीक्ष्य परितो दध्यौ भवन्तं हरे। ऊचे चाम्बुजभूरमूनैः सुराः सत्यं दरिद्र्या वचः नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः। सर्वे शर्वपुरःसरा वयमितो गत्वा पयोवारिधिं नत्वा तं स्तुमहे जवादिति ययुः साकं तवाकेतनं। ते मुग्धानिलशालिदुग्धजलदेः तीरं गता सङ्गताः यावत् त्वत्पदचिन्तनैकमनसः तावत् सपातो जबुः। त्वद्वाचं हृदये निशम्य सकलान् आनन्दयन् ऊचिवान् आख्यात परमात्मना स्वयमहं वाक्यं तदा कर्ण्यताम्। जाने दीनदशामहं दिविशदां भूमेश भीमैर्नृपैः तत्क्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना। देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमिति त्वदीयवचनं पातो जबुरुचिवान्। श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित स्वान्तेष्वीशगतेषु तावक कृपा पीयूषतृप्तात्मसु। विख्याते मधुरापुरे किल भवत् सान्निध्यपुण्योत्तरे धन्यां देवकनन्दनाम् उदवहत् राजा स शूरात्मजः। उद्वाहावसितौ तदीयसहजः कंसोत सम्मानयन् एतौ सूततया गतः पतिरते व्योमोतया त्वद्गिरा। अस्यास्त्वाम् अतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुम् अन्तिकगतां तन्वीं कृपाणीमदात्। गृह्णानश्चिकुरेषु तां कलमतिः शौर्यैश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोत यातो गृहान्। आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा। तावत् त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरं यूयं नन्वसुरासुराश यदवो जानासि किं न प्रभो। मायावी स हरिर्भवद्वदकृते भावी सुरप्रार्थनात् इत्याकर्ण्ययदून् अदूधुनदसौ शौरेश्च सूनूनहन्। प्राप्ते सप्तमगर्भतामहिपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सच्चित्सुखैकात्मकः। देवक्या जठरं विवेशितविभो संस्तूयमानः सुरैः स त्वं कृष्णविदूय रोगपटलीं भक्तिं परां देहि मे। श्रीकृष्ण शरणं मम।
गोपिका जीवनस्मरणं गोविन्द गोविन्द।